श्रीराज्ञी स्तोत्रं निखिलदेव महर्षि पूज्या सिंहासना त्रिनयना भुजगोपवीता सें राज्ञी सदा भगवती भवतु प्रसन्ना जन्माटवीप्रदहनीदवह्निभूता तत्पादपङ्कजरजोगतचेतसाम्या श्रेयोवतां सुकृतीनां भवपां सभेत्रीं राज्ञी सदा भगवती भवतु प्रसन्ना देव्याययादनुजराक्षसदुष्टचेतो न्यग्भावितं चरननुपुरसिञ्जितेना इन्द्रादिदेवहृदयं प्रविकासयन्ति राज्ञी सदा भगवती भवतु प्रसन्ना दुःकार्णवीः पतितं शरणागतं या चोद्धत्यसा धाम परं दयाप्तिः विष्णुर्गजेन्द्रमिव भीतभयापहर्त्री राज्ञी सदा भगवती भवतु प्रसन्ना यस्या विचित्रमखिलं हि जगत्प्रपञ्चं कुक्षौ विलीनमपि सृष्टिविसृष्टिरूपात् आविर्भवत्यविरतं चिदचित्स्वभावम् राज्ञी सदा भगवती भवतु प्रसन्ना यत्पादपङ्कजरजः कणप्रसात् योगीश्वरैर्विगतकल्मशमानशैस्तत् प्राप्तं पदं जनिविना परं सा राज्ञी सदा भगवती भवतु प्रसन्ना पङ्कज रजांसि मनोमलानि सम्मार्जयन्ति शिवविष्णुविरिञ्चिदेवैः मृग्याण्यपश्चिमतनोः प्रणुतानि माता राज्ञी सदा भगवती भवतु प्रसन्ना यद्धर्षणामृतनदीमहदोगयुक्ता संप्लावयत्य किलभेदगुहास्वनन्ता तृष्णा हरा सुकृतीनां भवतापहर्त्री राज्ञी सदा भगवती भवतु प्रसन्ना यत्पादचिन्तनदिवाकरस्पिमालां चान्तर्बहिष्करणर्कसरोजषण्डम् ज्ञानोदये सति विकास्य तमोपहर्त्री राज्ञी सदा भगवती भवतु प्रसन्ना हंसस्थिता सकलसप्तमयी भवानी वाग्वादिनी हृदयपुष्करचारिणीया हंसी व हंसरजनीश्वर वह्नि राज्ञी सदा भगवती भवतु प्रसन्ना या सोमसूर्यवपुषा सततं सरन्ति मूलाश्रयात्तडि दिवा मध्यस्थिता सकलनाडिसमूहपूर्णा राज्ञी सदा भगवती भवतु प्रसन्ना ्यापूरितसमस्त जगद्विचित्रा मातृप्रमेय परिमाणतया च कास्ति या पूर्णवृत्यहमिति स्वपदाधिरूढा राज्ञी सदा भगवती भवतु प्रसन्ना या क्रमतया प्रविभाति नि स्वातन्त्र्यशक्तिरमलागतभेदभावा स्वात्मस्वरूपसु विमर्श परैः सुगम्या राज्ञी सदा भगवती भवतु प्रसन्ना याकृत्य पञ्चकनिभालनलालशैस्तैः सन्दृश्यते निखिल वेद्यगतापि शस्वात् सां तृता परप्रमातृपदं विशन्ति राज्ञी सदा भगवती भवतु प्रसन्ना यानुत्तरात्मनि पदे परमामृताब्धौ स्वातन्त्रशक्तिलहरीव बहिः सरन्ति संलीयते स्वरसतः स्वपदे सभावा राज्ञी सदा भगवती भवतु प्रसन्ना मेरा सदैव हि दरीषु विचित्रवाग्भिर् गायन्ति या भवन्तीं परिवादिनीभिः विद्याधरा हि पुलकाङ्कितविक्रहा सा राज्ञी सदा भगवती भवतु प्रसन्ना राज्ञी सदा भगवती मनसा स्मरामि राज्ञी सदा राज्ञी सदा भगवती शिरसा नमामि राज्ञी सदा भगवती शरणं प्रपद्ये राज्ञा स्तोत्रमिदं पुण्यं यः पठेद् भक्तिमानरः देव्या सादेन शिवसायुज्यमाप्नुयात् इति श्रीविद्याधरविरचितम् श्रीराज्ञी स्तोत्रम् सम्पूर्णम्